वृक्षे नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमो अश्वेभ्यो विश्वरूपेभ्यः क्षुल्लकेभ्यश्च वो नमो ज्ञाय च रेष्म्याय च नमो ज्येष्ठाय च प्रक्षिरते च नमो भक्किरिकेभ्यो देववृक्षे नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमो अश्वेभ्यो विश्वरूपेभ्यः क्षुल्लकेभ्यश्च वो नमो ज्ञाय च रेष्म्याय च नमो ज्येष्ठाय च प्रक्षिरते च नमो भक्किरिकेभ्यो देवेभ्यश्च वो नमो ज्ञाय च रेष्म्याय च नमो ज्येष्ठाय च प्रक्षिरते च नमो भक्किरिकेभ्यश्च वो नमो ज्ञाय च रेष्म्याय च नमो ज्येष्ठाय च प्रक्षिरते च नमो भक्किरिकेभ्यो